एकादश स्कन्धः अतः पञ्चदशोऽध्यायः श्लोक 1 श्रीभगवानुवाच जितेन्द्रियस्य युक्तस्य जितश्वासस्य योगिनः मयि धारयतश्चेत् उपतिष्ठन्ति सिद्धयः श्रीभगवानुवाच जितेन्द्रियस्य युक्तस्य जितश्वासस्य योगिनः मयि धारयतश्चेत् उपतिष्ठन्ति सिद्धयः। उद्धव उवाच तया धारणया कास्वित् कथंचित् सिद्धिरच्युत ततिवा सिद्धयो ब्रूहि योगिनां सिद्धिदो भवान् श्रीभगवानुवाच सिद्धयो अष्टादश प्रोक्ता धारणा योगपारगैः तासाम् अष्टौ मत्प्रधाना दशैव गुणहेतवः श्रीभगवानुवाच सिद्धयो अष्टादश प्रोक्ता धारणा योगपारगैः तासाम् अष्टौ मत्प्रधाना दशैव गुणहेतवः। अनिमा महिमामूर्ते लघिमा प्राप्तिरिन्द्रियैः प्राकाम्यं सुतदृष्टेन शक्तिः प्रेरणमीशिता गुणेषु असङ्गो वशिता यत्कामः तदवस्यति एतामे सिद्धयः सौम्य अष्टौ अष्टावौत्पत्तिकामताः
एकामे सिद्धयः सौम्य अष्टावोत्पत्तिकामताः एकामे सिद्धयः सौम्य अष्टावोत्पत्तिकामताः गुणेषु असङ्गो वशिता यत्कामः हरस्यते एकामे सिद्धयः सौम्य अष्टावोत्पत्तिकामताः अनूर्मिमत्वं देहेऽस्मिन् दूरश्रवणदर्शनम् दूरमिमत्वं देहेऽस्मिन् दूरश्रवणदर्शनम् अनूर्मिमत्वं देहेऽस्मिन् दूरश्रवणदर्शनम् मनोजवः कामरूपं परकायः प्रवेशनम् मनोजवः कामरूपम् परकायप्रवेशनम् मनोजवः कामरूपम् परकायप्रवेशनम् अनूर्मिमत्वं देहेऽस्मिन् दूरश्रवणदर्शनम् मनोजवः कामरूपम् परकायप्रवेशनम् स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनम् स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनम् स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनम् यथा सङ्कल्पसंसिद्धिः आज्ञा प्रतिहता गतिः यथा सङ्कल्पसंसिद्धिः आज्ञाप्रतिहता गतिः यथा सङ्कल्पसंसिद्धिः आज्ञाप्रतिहता गतिः स्वच्छन्दमृत्युर्देवानां सह क्रीडानुदर्शनम् यथा सङ्कल्पसंसिद्धिः आज्ञाप्रतिहता गतिः त्रिकालद्वन्द्वमद्वन्द्वम् परचित्ताद्यभिज्ञता त्रिकालज्ञत्वमद्वन्द्वम् परचित्ताद्यभिज्ञता त्रिकालज्ञत्वमद्वन्द्वम् परचित्ताद्यभिज्ञता अग्नि अर्काम्बुविषादीनां प्रतिष्ठम्भोपराजयः अग्ने अर्काम्बुविषादीनां प्रतिष्ठम्भोपराजयः अग्ने अर्काम्बुविषादीनां प्रतिष्ठम्भोपराजयः त्रिकालज्ञत्वमद्वन्द्वम् परचित्ताद्यभिज्ञता अग्नि अर्काम्बुविषादीनां प्रतिष्ठम्भोपराजयः एताश्चोदेशतः प्रोक्ता योगधारणसिद्धयः एताश्चोदेशतः प्रोक्ता योगधारणसिद्धयः एताश्चोदेशतः प्रोक्ता योगधारणसिद्धयः यया धारणया या स्यात् यथा वास्यानि बोध मे यथा वास्यानि बोधने यया धारणया स्यात् यथा वास्यानि बोधने एताश्चोदेशतः प्रोक्ता योगधारणसिद्धयः यया धारणया स्यात् यथा वास्यानि बोधने भूतसूक्ष्मात्मनिमयी तन्मात्रं धारयेन्मनः भूतसूक्ष्मात्मनिमयी तन्मात्रं धारयेन्मनः भूतसूक्ष्मात्मनिमयी तन्मात्रं धारयेन्मनः अनिमानमवाप्नोति तन्मात्रोपासको मम अनिमानमवाप्नोति तन्मात्रोपासको मम
उपासको मम महत्यात्मन्मयि परे यथा संस्थं मनो दधत् महत्यात्मन्मयिपरे यथा संस्थं मनोदधत् महत्यात्मन्मयिपरे यथा संस्थं मनोदधत् महिमानमवाप्नोति भूतानां च पृथक् पृथक् महिमानमवाप्नोति भूतानां च पृथक् पृथक् महिमानमवाप्नोति भूतानां च पृथक् पृथक् महत्यात्मन्मयिपरे यथा संस्थं मनोदधत् महिमानमवाप्नोति भूतानां च पृथक् पृथक् परमाणुमये चित्तं भूतानामगिरञ्जयन् परमाणुमये चित्तं भूतानामगिरञ्जयन् परमाणुमये चित्तं भूतानामगिरञ्जयन् कालसूक्ष्मार्थतां योगे लघिमानमवाप्नुयात् कालसूक्ष्मार्थतां योगे लघिमानमवाप्नुयात् कालसूक्ष्मार्थतां योगे लघिमानमवाप्नुयात् परमाणुमये चित्तं भूतानामगिरञ्जयन् कालसूक्ष्मार्थतां योगे लघिमानमवाप्नुयात् धारयन्मय्यहं तत्त्वे मनोवैकारिकेऽखिलम् धारयन्मय्यहं तत्त्वे मनोवैकारिकेऽखिलम् धारयन्मय्यहं तत्त्वे मनोवैकारिकेऽखिलम् सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः धारयन्मय्यहं तत्त्वे मनोवैकारिकेऽखिलम् सर्वेन्द्रियाणाम् आत्मत्वं प्राप्तिं प्राप्नोति मन्मनाः महत्यात्मनि यः सूत्रे धारयेन्मयि मानसम् महत्यात्मनीयस्योत्रे धारयेन्मयि मानसम् महत्यात्मनीयस्योत्रे धारयेन्मयि मानसम् प्राकाम्यं पारमेष्ट्यं मे विन्दते अव्यक्तजन्मनः प्राकाम्यं परमेष्ठिं विन्दते व्यक्तजन्मनः प्राकाम्यं परमेष्ठ्यं मे विन्दते व्यक्तजन्मनः महत्यात्मनीयस्योत्रे धारयेन्मयि मानसम् प्राकाम्यं परमेष्ठ्यं मे विन्दते व्यक्तजन्मनः विष्णोत्यधीश्वरे चित्तं धारयेत् कालविग्रहे विष्णोऽन्तरीश्वरे चित्तं धारयेत् कालविग्रहे विष्णोऽन्तरीश्वरे चित्तं धारयेत् कालविग्रहे स ईशित्वम् अवाप्नोति क्षेत्रक्षेत्रज्ञचोदना अवाप्नोति क्षेत्रक्षेत्रज्ञचोदना सनीशत्वम् अवाप्नोति क्षेत्रक्षेत्रज्ञचोदना विष्णोऽत्यधीश्वरे चित्तं धारयेत् कालविग्रहे सनीशत्वम् अवाप्नोति क्षेत्रक्षेत्रज्ञचोदना नारायणे तुरीयाख्ये
भगवच्छब्दशब्दिते नारायणे तुरीयाख्ये भगवच्छब्दशब्दिते नारायणे तुरीयाख्ये भगवच्छब्दशब्दिते मनोमय्या ददत्योगी मद्धर्मावशिताभियात् मनोमय्या ददत्योगी मद्धर्मावशिताभियात् मनोमय्या ददत्योगी मद्धर्मावशिताभियात् नारायणे तुरीयाख्ये भगवच्छब्दशब्दिते मनोमय्या ददत्योगी मद्धर्मावशिताभियात् निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्दमाप्नोति यत्र कामो वसीयते परमानन्दमाप्नोति यत्र कामो वसीयते परमानन्दमाप्नोति यत्र कामो वसीयते निर्गुणे ब्रह्मणि मयि धारयन् विशदं मनः परमानन्दमाप्नोति यत्र कामो वसीयते श्वेतद्वीपपतौ चित्तम् शुद्धेदन्नमये मयि श्वेतद्वीपपतौ चित्तम् शुद्धे धर्ममये मयि श्वेतद्वीपपतौ चित्तम् शुद्धे धर्ममये मयि धारयन् श्वेततां याति षडोर्विरहितो नरः धारयन् श्वेततां याति षडोर्विरहितो नरः धारयन् श्वेततां याति षडोर्विरहितो नरः श्वेतद्वीपपतौ चित्तम् शुद्धे धर्ममये मयि धारयन् श्वेततां याति षडोर्विरहितो नरः मय्याकाशात्मनि प्राणे मनसा घोषमुद्वहन् मय्याकाशात्मनि प्राणे मनसा घोषमुद्वहन् मय्याकाशात्मनि प्राणे मनसा घोषमुद्वहन् तत्रोपलब्धा भूतानां हंसो वाच शृणोत्यसौ तद्यापलब्धा भूतानां हंसो वाच शृणोत्यसौ तद्यापलब्धा भूतानां हंसो वाच शृणोत्यसौ मय्याकाशात्मनि प्राणे मनसा घोषमुद्वहन् तद्यापलब्धा भूतानां हंसो वाच शृणोत्यसौ चक्षुस्तु अष्टरि संयोज्य त्वष्टारमपि चक्षुषे चक्षुस्तु अष्टरि संयोज्य त्वष्टारमपि चक्षुषे चक्षुस्तु अष्टरि संयोज्य त्वष्टारमपि चक्षुषे मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् चक्षुस्तु अष्टसंयोज्य त्वष्टारमपि चक्षुषे मां तत्र मनसा ध्यायन् विश्वं पश्यति सूक्ष्मदृक् मनोमयि सुसंयोज्य देहं तदनुवायुना मनोमयि संयोज्य देहं तदनुवायुना मनोमयि संयोज्य देहं तदनुवायुना
मद्धारणानुभावेन तत्रात्मा यत्र वै मनः मद्धारणानुभावेन तत्रात्मा यत्र वै मनः मद्धारणानुभावेन तत्रात्मा यत्र वै मनः मनोमयि संयोज्य देहं तदनुभाविना मद्धारणानुभावेन तत्रात्मा यत्र वै मनः यदा मन उपादाय यद्यद्रूपं बुभूषति यदा मन उपादाय यद्यद्रूपं विभूषति यदा मन उपादाय यद्यद्रूपं विभूषति तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः यदा मन उपादाय यद्यद्रूपं विभूषते तत्तद्भवेन्मनोरूपं मद्योगबलमाश्रयः परकायं विशंसिद्ध आत्मानं तत्र भावयेत् परकायं विशंसिद्ध आत्मानं तत्र भावयेत् परकायं विशंसिद्ध आत्मानं तत्र भावयेत् पिण्डं हित्वा विशेत् प्राणो वायुभूतः षडङ्घ्रिवत् पिण्डलहित्वाभिषेक्प्राणो वायुभूतश्चरन्धिवत् पिण्डलहित्वाभिषेक्प्राणो वायुभूतश्चरन्धिवत् परकायं विशंसिद्ध आत्मानं तत्र भावयेत् पिण्डं हित्वाभिषेक्प्राणो वायुभूतश्चरन्धिवत् पार्ष्ण्या आपीड्य गुदं प्राणं सुदुरः कण्ठमूर्धसु आरोप्य ब्रह्मरन्ध्रेण ब्रह्मणीत्वोत्सृजेत्तनुम् आरोप्य ब्रह्मरन्ध्रेण ब्रह्मणीत्वोत्सृजेत्तनुम् आरोप्य ब्रह्मरन्ध्रेण ब्रह्मणीत्वोत्सृजेत्तनुम् पार्ष्ण्यापीड्यं प्राणं हृदयं कण्ठमूर्धसु आरोप्य ब्रह्मरन्ध्रेण ब्रह्मणीत्वोत्सृजेत्तनुम् विहरिष्यन् सुराक्रीडे मत्स्थं सत्त्वं विभावयेत् यस्यत्सुराक्रीडे मत्स्थं सत्त्वं विभावयेत् विहरिष्यन् सुराक्रीडे मत्स्थं सत्त्वं विभावयेत् विमानेन उपतिष्ठन्ते सत्त्ववृत्तिः सुरस्त्रियः विमानेन उपतिष्ठन्ते सत्त्ववृत्तिः सुरस्त्रियः विमानेन उपतिष्ठन्ते सत्त्ववृत्तिः सुरस्त्रियः विहरिष्यन् सुराक्रीडे मत्स्थं सत्त्वं विभावयेत् विमानेन उपतिष्ठन्ते सत्त्ववृत्तिः सुरस्त्रियः श्रीहरये नमः हरे नमः